हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुगतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुगतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह
आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृणमयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशु
पशूनां रूपमन्यस्य मयि श्रेयसतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि च कलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृणमयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृणमयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कां सोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेयसतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि च कलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कां सोऽस्मितां मृणप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या
बाह्यालक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेयसतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि चिकलित वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेयसतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि चिकलित वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये
प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलित वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपावे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलित वस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां
मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं
गामस्त्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्त्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेण स्थितां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।
ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदमावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां नृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुगतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपास्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहम् सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदमावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां नृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुगतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां ऋणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तौ वृक्षोत बिल्वः तस्य फलानि तपसा नुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे श्रियं मनसा काममाकोतिं वाचा सत्यमधीमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपास्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह
आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृणमयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा सत्यमसेमहि पशूनां रूपमन्यस्य मयि श्रेष्ठतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीं आपश्यन्तु इष्टानि चिकलितवस मे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तां पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां मृण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपहवे श्रीर्मा देवी जुषतां कांसोऽस्मितां मृणप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिह पहवे श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणं प्रपद्ये अलक्ष्मीर्मेन स्थितां त्वां मृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो यान्त्रायास्य बाह्या लक्ष्मी उपैतु मां देवसखा कीर्तेश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे च्युत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिम् असमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्श नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपवे स्त्रियं मनसा काममाकोतिं वाचा
सत्यमसेमहि पशूनां रूपमन्यस्य मयि श्रेयसतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्यन्तु इष्टानि चिकलितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले आद्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां मृण्मयीं लक्ष्मीं जातवेदो मावह आद्रां यकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां मृण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हृण्यं प्रभूतं गावो दास्य स्वान्विन्देयं पुरुषानहं या शुचिः प्रयतो भूत्वा जुह्यादाज्यमन्वहं सूक्तं पञ्चदशं च श्रीकामः सततं जपेत् महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्।